Om Sri Gurubhyo Namaha Harih Om Gananam Dva Ganapati Gumhava Mahe Kavim Kavinam Upamashravastamam Jeshtharajam Brahmanam Brahmanastvata Alashrunvannoti Vissidasadanam Sri Mahaganadhipataye Namaha Asya Sri Rudrasya Prasthrasya Aghora Rushihi Anushtup Chandaha Sankarshana Murti Swarupo Yosavaditya Paramapurusha Svadesha Rudro Devata Agnikratu Jaramaya Mishtakaya Gumsata Rudriye Japabhijeke Viniyoga Namashyambhaveja Agnihotratmane Angushthabhyan Namaha Mayobhaveja Darshapurnamasatmane Tadjaribhyan Namaha Namashyankarayaja Chaturmasyatmane Majjamabhyan Namaha Mayaskarayaja Nirudhapashubandhatmane Anamikabhyan Namaha Namashivayaja Jyotishtomātmane kanishthikābhyān namaha Sivatarāyata sarvakrutvātmane karatalakarapushthābhyān namaha Namashyambhaveja agnihotrātmane hrudayāya namaha Mayobhaveja darshapurnamāsātmane shirase svāha Namashyankarāyata chaturmāsyātmane sikhāyai vashat Mayaskarayaja Nirudhapashubandhatmane kavajayaham Namashivayaja Jyotishtomātmane netratrayaya vaushat Sivatarayaja Sarvakratvātmane hastraya phat Bhurbhurasuvaromiti digbandhaha Jhanam Apatalanabhastalantabhuvanabrahmandamabhispurat Jyotispatikalingamolivilasatpurnenduvandhamrutaihi Astokaplutamekamishamanishamrutraluvakanjapan Jayedipsitasiddhayedhruvapadam viprobhishinchetshivam Brahmandam vyaptadehabhasitahimarujabhasamanabhujangaihi Kanthe kalah kapardah kalitashashikalah chandakodhanahasvah Triyaksha rudraksha malasulalita vapushashambhavamurti bhedah Rudrasri rudrasokta prakatitaribhavarah prayachchandu saukshyam Om namo bhagavate rudraya Om nam Namaste Rudramanyava Utodhaishave Namaha Namaste Astudhanvane Bahubhya Matade Namaha Yadaisha Sivatama Sivam Bhagavate Dhanuho Sivacharavya Yadavatayana Rudramrudaya Yade Rudra Sivatano Raghora Papakashini Tayanastanu Vashantama Yagirishantabhijakasi Yāmiśaṁgirishantahastepibharśyastave Sivāṅgirikratāṅgurumāhikumsepurushanjakata Sivenavacasātvāgirishachyāvadāmasi Yathānasarvamijyakatayakṣvakumsumanāsata Adhyavocatadhibhaktāprathamodeivyābhiṣaka Ahikuscha sarvān jambhayan sarvāscha yātu dhānyaha Asavyastāmra aruna utababhrusvu mangalaha Ye jemākum rudra abhito dikshusrita sahasra chobaiśākum hedayimahe Asavyabhasarpati nilagri bhavilohitaha Utainam gopa adrushan adrushan udhāryaha Udainam Vishwa Bhutani Sadrushto Mrudayadinaha Namo Astuni Lagrivaya Sahasrakshaya Midhuche
अधो ये अस्य सत्वानो हन्तेभ्यो करन् नमः प्रमञ्जथम् वनस्त्वमुभयोरात्मयोर्जाम् याश्च देहस्त इह वःपराता भगवो भव अवदत्यधनुष्वकम् सहस्राक्षसतेषुधे निशील्यशैल्यानाम् मुखा शिवो नः सुमना भव विज्यन्धनः कपद्दिनो विशल्यो बाणवागुम्भुता अनेशन्धस्येषव आभुरस्य निषङ्गधिः या ते हे धर्मेढुष्टमहस्ते बभूवते धनुः तयास्मानुविश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्मायुधायानादताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् दवधन्वने परिते धन्वनो हेतिरस्मान् वृणक्तुभिश्वतः अधो ययुधिस्तभारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनाम् पतये नमो नमो बभ्रुशाय विव्याधिनेन्नानाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवस्येत्यैकताम् पतये नमो नमो रुद्राय तथाविने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वनानाम् पतये नमो नमो रोहिताय पतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भवन्तये वारिवस्तुताय औषधीनाम् पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनाम् पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे सेनानाम् पतये नमो नमो निषङ्गिण युषधिपते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते सायूनाम् पतये नमो नमो निजेदवे परिचरायारण्यानाम् पतये नमो नमः श्रुकामिभ्यो जिघागुंसद्भ्योमुष्णताम् पतये नमो नमो श्रीमध्वानक्तञ्जरभ्यः प्रगुन्दानाम् पतये नमो नम उष्णीषिणे गिरिजराय कुलुञ्जानाम् पतये नमो नम श्रीमध्वानन्वामिभ्यश्च वो नमो नम आतङ्गानेभ्यः प्रतितधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः स्वभाभ्यः स्वभावदिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपदिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविध्यन्देभ्यश्च वो नमो नम उगणाभ्यस्तृगुम्भतेभ्यश्च वो नमो नम वृत्सेभ्यो वृत्सपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपदिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो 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 रथेभ्यो रथपदिभ्यश्च वो नमो नमस्येनाभ्यश्चेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निधारेभ्यश्च वो नमो नम इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वरिभ्यश्च वो नमो नमः श्वभ्यः श्रवदिभ्यश्च वो नमः
namo bhavaya ja rudraya ja namah sarvaya ja pashupataye ja namo nilagrivaya ja siddhikanthaya ja namah pravartine ja vyuktakeshaya ja namah sahasrakshaya ja shatathanvane ja namo girishaya ja sipivishtaya ja namo vidhushtamaya ja shumare ja namo ahraswaya ja vamanaya ja namo brahate ja varishiyate ja namo vrukhaya ja samvardhane ja namo agriyaya ja prathamaya ja namo आशवे चाजिराय जनमस्यीघ्रियाय जसीभ्याय जनम ओन्याय जावस्वन्याय जनमस्रोदस्याय जद्दीप्याय जा नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः श्रोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्भर्याय च खल्याय च नमः श्रोत्याय चापधान्याय च नमो वन्याय च कक्षाय च नमः श्रमाय च प्रतिश्रमाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चामभिन्नते च नमो भर्मिले च वरोधिने च नमो बिल्मिले च कवचिले च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृजाय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णेरवेराजुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्साय च नमः काट्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुराय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ध्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थाय च कुर्याय च नमः पाणि याय जाभार्याय जनमः प्रतरणाय दोत्तरणाय जनमः आधार्याय चालाद्याय जनमः शिष्प्याय च भेण्याय जनमस्य गत्याय च प्रवाह्याय च नम हिरण्याय च प्रवत्साय च नमः कृगंशिलाय च क्षयणाय च नमः कबर्दिने च पुलस्तये च नमो गोष्ठ्याय च गुह्याय च नमः स्थल्प्याय च गेह्याय च नमः कात्याय च गह्वरेष्ठाय च नमो आर्तलय्याय च निवेश्याय च नमः पागंसव्याय च रजस्याय च नमः शुष्क्याय च हरिद्याय च नमो लोप्याय च लभ्याय च नमः ऊर्व्याय च शून्याय च नमः पन्याय च वन्नसज्जाय च नमो मकरमाणाय चाभिघ्नते च नमः आख्यतते च प्रक्षिदते च नमो वह्निरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्मत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीभक्तेभ्यः द्रापे अन्धसस्पते दरिद्रान्नीललोहिता येषाम् वरुषाणामेषाम् वशूनाम् माभेर्मा रोमो येषाम् किञ्चन मम याते रुद्रशिवातनो शिवाभिश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नामृणजीवसे इमागुम् रुद्राय तमसे कभद्युने क्षयद्वीराय प्रभामहे मद्यम् यथा नश्यमसद्विपदे चतुष्पदे विश्वम् पृष्टम् ग्रामे अस्मिन्ननातरम् मृणानरुद्रोतनामयस्कृधिक्षयद्वीराय नमसा विधेमते यच्छञ्जयाश्च मनुराये पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमान अर्भकम् मानमुक्षरन्तमुतमानमुक्षितम् मानोधिः पितरम् वोत मातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतन ये मान आयुषुमानो गोषुमानो अस्येषु वीरिषः वीरान्मानो रुद्रभामिनोऽवधीर्हविष्मन्तो नमसा विधेमते
आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्रमस्मेते अस्तु रक्षा च नो अधिजदेव ब्रूह्यथा च नः शर्मयच्छद्विवर्हाः स्तुहि श्रुतम् कर्तसदम् युवानम् मृगन्न भीममुपहर्तुमुग्रम् गुरुडाय हृद्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः परिणो रुद्रस्य हेतुर्वृणक्त्वपरिद्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुश्वमीढ्वस्तोकायतनयाय मृडया मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्तिम् वसा न आचरपि नाकम् बिभ्रदागहि विकिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम् हेतयोऽन्यमस्मन्निपपन्तुताः सहस्राणि सहस्रधा बाहुवास्तव हेतयः तासामीशा न भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् तेषागम् सहस्रयो जने मधन्वानि तन्मसि अस्मिन्महत्यह्नवेऽन्तरिक्षे भव अधि नीलग्रीवास्य दिगण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवास्य दिगण्ठादिवकम् रुद्रागुपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतया विशिधासः कभर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम्बधिरक्षय ऐलभृदायव्युधः ये तीर्थानि प्रचलन्ति सुगावन्तानि शङ्गिणः य एतावन्तस्य भूयागुंसश्च दिशो रुद्राविदस्थिरे तेषागुम् सहस्रयो जनेऽवधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याम् येऽन्तरिक्षे ये दिव्येषामन्नम् वातो वर्षमिषभस्केभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो देचेर्दशोऽर्ध्वास्तेभ्यो नमस्ते नो मृळयम् ततेयम् धिष्मायश्च नो द्वेष्टिलम् भोजम् भेदधामि त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् पूर्वारुगमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमयुतम् पाशा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यभे स्वाहा मृत्यभे स्वाहा प्राणानाम् ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्ति शान्ति शान्तिः विष्णो सजाषसेवावर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसृतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे बाणश्च मे व्यानश्च मे सुश्च मे चित्तम् च माधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च मवोजश्च मे सहश्च मायुश्च मे जरा च म आत्मा च मे धनोश्च मे जन्म च मे ङ्गानि च मे स्थानि च मे भुरोगुंश च मे शरीराणि च मे ज्येष्ठम् च महाधिपत्यम् च मे मन्युश्च मे भामश्च मेमश्च मेऽम्भश्च मे देवा च मे महिमा च मे वरिमा च मे प्रथिमा च मे भर्ष्मा च मे द्राघुया च मे वृद्धम् च मे वृद्धिश्च मे भक्तिम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वशश्च मे त्रिषश्च मे क्रीडा च मे मोदश्च मे जातम् च मे जनिष्यमाणम् च मे सूक्तम् च मे सुहृदम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च मे
sukanjame subadhanjama adhanjama adhishchame kluptanjame kluptishchame madishchame sumadishchame sinjame mayashchame priyanjame nukamashchame kamashchame soumanasashchame bhadranjame shreyashchame vasyashchame yashashchame bhagashchame dravinanjame yantajame dhattajame kshemashchame dhrutishchame vishwanjame mahashchame samvichchame jnatranjame sushchame prasushchame siranjame layashchame ratanjame mrutanjame yakshmanjame ramayashchame jivadushchame dibhayatmanjame namitranjame जमे भयं जमे सुखं जमे शयनं जमे सूषा जमे सुदिनं जमे ऊर्च मे सौनृता च मे पयश्च मे रसश्च मे घृतं च मे मधुच मे सद्भिश्च मे सपेतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मौद्भिर्जं च मे रजश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भोजश्च मे पूर्णं च मे पूर्णकरं च मे क्षतिश्च मे कूजवाश्च मे अन्नं च मे क्षच्च मे व्रीहयश्च मे जवाश्च मे माघाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मधुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामागाश्च मे निवाराश्च मे अस्माच मे मृत्तिकाच मे गर्यश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीलं च मे त्रपश्च मे श्यामं च मे लोहं च मे अग्निश्च आपश्च मे विरुधश्च मौषधयश्च मे कृष्णभच्यं च मे कृष्णभच्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कम्म च मे शक्तिश्च मेऽर्धश्च मयेमश्च मयितिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विश्वश्च म इन्द्रश्च मे शिरौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे जौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मेधिपतिश्च म उपागुंसुश्च मेऽन्तर्यामश्च म इन्द्रमायमश्च मे मैत्रावरुणश्च माश्विनश्च मे प्रस्थानश्च मे शुक्रश्च मे मन्धीज म आग्रजणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुद्ग्रहाश्च मे दिग्राह्याश्च म इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्रीपदश्च मे हारीयोजनश्च मे युद्धश्च मे बर्हिश्च मे वेदिश्च मे धिष्णुयाश्च मे सृजश्च मे जमघाश्च मे ग्रावाणश्च मे स्वरवश्च मौपरवाश्च मे धृषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे बोधभृत्य म आधवनीयश्च म आग्नेयीर्घं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोणाशाश्च मे वजनाश्च मे वमृधश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे जौश्च मे शक्वरीरङ्गुलयो विशश्च मे यज्ञेन कल्पन्तामृत्य मे साम च मे स्तोमश्च मे ययुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे होरात्रयो ऋष्या बृहद्रथन्धरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे दिच्यवाच मे दिच्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच मे तुर्यौही च मे पष्टवाच मे पष्टौही च मुक्षा च मे वशा च मर्षभश्च मे वेहश्च मे लड्वान् च मे धेनुश्च महायज्ञेन कल्पताम् प्राणायज्ञेन कल्पताम् अपानायज्ञेन कल्पताम् ज्ञानायज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रं यज्ञेन कल्पताम् मनोयज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मायज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम्
एकाजमे तिस्रस्य मे पञ्चजमे सप्तजमे नवजम एकादशजमे त्रयोदशजमे पञ्चदशजमे सप्तदशजमे नवदशजम एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मेऽष्टौचमे द्वादशचमे षोडशचमे विंशतिश्च मे चतुर्विंशतिश्च मेऽष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशच्च मेऽष्टाचत्वारिंशच्च मे वाजश्च प्रथमश्चापितश्च क्रतुश्च सुमश्च मूर्धाजमयश्चान्ताजनश्चान्तश्च भौवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनर्यज्ञनेर्बृहस्पतिरुक्थामदानिषद्विश्वे देवास्वोक्तवाजः पृथिवीमधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमनिष्यामि मधुमतीम् देवेभ्यो वाचमुद्यासकम् शुश्रूषेण्याम् मनुष्येभ्यस्तम् मा देवावन्तु शोभायै पितरो नमदन्तो ॐ शान्ति शान्ति शान्तिः ॐ तच्छञ्जोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्पुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् शन्नास्त्वद्विपदे सञ्जतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभूमिम् विश्वतो भृत्वा अर्चतिष्ठद्दशाङ्गुलम् पुरुष एवेदकम् सर्वम् यद्भूतम् यच्च भव्यम् उताम्रतत्वस्येशानः विदन्धेनातिरोहति एतावारस्य महिमा अतोज्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्वबुधैत्पुरुषः पादोऽस्येहा भवात्पुनः ततो विश्वम् व्यक्रामद शासनानशने अभि तस्माद्विराडजायत विराजो अधिपुरुषः स जातोऽत्यरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतम्बत वसन्तो अस्यासीदाज्यम् ग्रीष्मयध्म शरद्धविः सप्तास्यासन्परिधयः त्रिः सप्त समिधः कृताः देवायज्ञम् तन्वानाः अबध्नम् पुरुषम् पशुम् तञ्जज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः संहृतम् मृषराज्यम् पशोगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः हर्जस्वामानिजज्ञिरे छन्दागुंसिजज्ञिरे तस्माद् यस्तस्मादजायत तस्मादश्वा अजायन्त ये देचो भयाततः गावो हजज्ञिरे तस्माद् तस्माज्जाता अजावयः यत्पुरुषम् यदधुः ्या व्यकल्पयन् मुखम् किमस्य कौ बाहो कामोरूपादा उच्यते ब्राह्मणास्य मुखमासीत् बाहोराजन्यः कृतः ऊरोदस्य यद्वै स्यः पद्भ्यागुम् शोद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोर्जौ समवर्तत पद्भ्याम् भोमिर्दिश श्रोत्रात् तथा लोकागम् अकल्पयन्
वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनुजदासे भाता पुरस्ताज्यमुदा जहार शक्रः प्रभिद्वान् प्रतिशस्यतस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अर्भ्यः सम्भोतः पृथिव्यैरसाच्या विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्ताद् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमाना बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति मेधसः यो देवेभ्य आगपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः समारुजाय ब्राह्मये ऋजम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असंवसे श्रीश्चले लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ यात्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण तच्छञ्जोरावृणीमहे जातुम् यज्ञाय जातुम् यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावह ताम् महावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयङ्गामश्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रबोधिनीम् श्रियम् देवीमुपह्वये श्रीर्मा देवीर्जुषताम् कांसोऽस्मिताम् हिरण्यप्राकारामार्द्राञ्जुलन्तीम् वृत्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवह्नाम् तामिहोपह्वये श्रियम् चन्द्राम् प्रभासाञ्जसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रवद्ये लक्ष्मीर्मे दृश्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽध बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुद्धिम् ददातु मे श्रुतिमादामराम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वाणि निर्नदमे गृहान् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाम् करीषिणीम् ईश्वरीकम् सर्वभूतानाम् तामिहोपह्वये श्रियम्
manasakkamamakotim vachasatyamadhimahi pashunakum rupamannasya mahishri srayatam yashaha kardamena prajabhuta mayi sambhava kardama sriyam vasayame kule mataram padmamalinim apasrajantasnigdhani chiklitavasame kruhe nikadevim mataram sriyam vasayame kule adram pushkarinim pushpim suvarnam hemamalinim Suryam Hiranmayim Lakshmim Jatavedo Mamavaha Ardham Yakkarinim Yashtim Pingalam Padmamalinim Chandram Hiranmayim Lakshmim Jatavedo Mamavaha Tam Mahavaha Jatavedo Lakshmim Anapagaminim Yasyam hiranyam prabhutangavo dasyo shvyana vindeyam purushanaham Yasya prayata bhotma juhuyala dhyamannaham Sriya panchadashat janja srikamasta tadanjapeta Anandah kardamas teva chikleta ite vishrutaha Shayaste traya putra sayam sri deva devata Padmanane padma voru padma akshi padma sambhave Tummam bhayasna padma akshi yena saukhyam labhamyaham Aswadayi chagodayi khanadayi mahadhane Khanam mejushadam devim sarvakamadha jiddhaye Putra-putra dhanam dhanyam hastyasvaja vigoradham Prajanam bhavasi mata arishpantam karotumam Chandrabhan lakshmi mishanam suryabham sriyameshwarim Chandrasuryagni sarvabham sri mahalakshmi mupasmahe Dhanam agyadhanam valurdhanam nuryo dhanam vasuho Dhanam indra brahaspadar varunam dhanam asnyute Vairate yasomam vipasomam vipadu vrutraha Somam dhanasya somino mahyam tatatu somini Nakrodho najamat saryam nalobho nasubhamatihi Bhavanta kruta punyanam bhaktanam sri soktan japet sada Varisham dute vibhavari divo abhrasya vidyutaha Roham to sarva bijanya pabrahmadvishodhi Padma priye padmani padma haste padma laye padma dalaya takshi Vishwapriye Vishnamanakrodhe Tvatpada Padmam Mahishannidhatsva Yasa Padmasanastha Vimilagatitati Padmapatrayatakshi Gambhira Padmana Vistana Varanamita Subhravastrotmariya Lakshmir Dimyair Gajendrair Manikanakajitai Snavidahe Varumhaihe Nityam sa padma hasta mama vasat gruhe sarva mangalya yukta Lakshmim kshira samudra rajatavayam sri rangadhameshwarim Dasi bhuta samastha deva vanitam lokaikadipankuram Sri manmandakatakshalabdha vibhavat brahmendra gangadharam Vam Trailokya Kutumbinim Sarasijam Vande Mukunda Priyam Suddha Lakshmir Moksha Lakshmir Jaya Lakshmir Saraswati Sri Lakshmir Vara Lakshmir Chaprasanna Mamasarvata Parankushopasham Abhiti Mudrankarair Vahantin Kamalasanasam Balakakoti Pratibhan Trinetram Bhajehamambhan Jagadishwarindam Sarva Mangala Mangalye Sive Sarvartha Sadhike Charanye Triyambake Devi Narayani Namostute
Lakshmija Vidmahe Vishnu Patrija Dhimahe Tanno Lakshmi Prajodayat Om Dhata Purastad Yamuda Jahara Chakra Pravidvan Pratishasya Tasraha Tamevam Vidvan Amruta Iha Bhavati Nānyah pantha ayanāya vidyate Sahasra zirsham devam visvākṣam visvajam bhuvam Vishvan nārāyanam devamakṣaram paramam padam Vishvadah paramān nityam Vishvan nārāyanakum harim Vishvame vedam purushastad vishvamupajīvati Patim Vishvasyātmeshvaragum Shāsvatagum Sivamachyutam Nārāyanam Mahāgyeyam Vishvātmanam Parāyanam Nārāyana Parajyotirātma Nārāyana Parah Nārāyana Param Brahmatattvan Nārāyana Parah Narayana paro dhyata dhyanam narayana para Yajya ginjit jagat sarvam drushyate shroyate piva Antar bahishyadat sarvam yapya narayana sthita Anantam avyayam kavikum samadrentam vishvashambhavam Patmakosha pratikashakum hrdayam japyadomukham Adho nishtya vidasyam denabhyam paritishthati Jvala mala kulam bhati vishvasyayatanam mahat Santatakam silabhistulam vatyakosha sannibham Tasyam te sushirakum sukshum dasvin sarvam pratishthitam Tasya madhye mahanagyar vishvarchar vishvato mukha Sobra bhagvi bhajan tishthan nahara vajarak kavihi Tiryayordhva madhashyayi rasmayasvasya santata Santapayatiswam dehamapadata lamasthakaha Tasya madhye vanhijika aniyo arbhavyamasthitaha Nilato yata madhyastad vijyulleghe vabhasvara Nivarasoka vattan vipita bhasvachanopama Tasya asikhaya madhye paramatma vyavasthita Sabrambha sadivasaharishendra swakshara paramasvara Yopam pushpam veda, pushpavan prajavan pushuvan bhavati Chandramava apam pushpam, pushpavan prajavan pushuvan bhavati Ya evam veda, yopam ayatanam veda, ayatanavan bhavati Agnirva apam ayatanam Ayatanavan bhavati Yognerayatanam veda Ayatanavan bhavati Apova agnerayatanam Ayatanavan bhavati Evam veda Yopam ayatanam veda Ayatanavan bhavati Vayurva apam ayatanam Ayatanavan bhavati Yobhayorayatanam veda Ayatanavan bhavati Apovai vayorayatanam Ayatanavan bhavati Ya evam veda Yobham ayatanam veda Ayatanavan bhavati Asavvaitapannapam ayatanam Ayatanavan bhavati Yomashyatapata ayatanam veda Ayatanavan bhavati Apova amashyatapata ayatanam Ayatanavan bhavati Ya evam veda
yopamayatanam veda ayatanavan bhavati chandramava apamayatanam ayatanavan bhavati yaschandramasa ayatanam veda ayatanavan bhavati apo vai chandramasa ayatanam ayatanavan bhavati ya evam veda yopamayatanam veda ayatanavan bhavati nakshatrani va apamayatanam ayatanavan bhavati yo nakshatranam ayatanam veda ayatanavan bhavati apo vai nakshatranam ayatanam ayatanavan bhavati ya evam veda yopamayatanam veda ayatanavan bhavati parjanyo va apamayatanam ayatanavan bhavati yah parjanyasyayatanam veda ayatanavan bhavati apo vai parjanyasyayatanam ayatanavan bhavati ya evam veda yopamayatanam veda ayatanavan bhavati samvatsaro va apamayatanam ayatanavan bhavati yah samvatsarasyayatanam veda ayatanavan bhavati apo vai samvatsarasyayatanam ayatanavan bhavati ya evam veda yopsunabham pratishthitam veda pratyeva tishthati intadvishnar balamaho kadirtih kim parayanam eko yaddharayad devaha vejati rodasi ubhe vātād viṣṇor balamāhoh akṣarāt dīptiruccate kṛpatāt dhārayat devaḥ yad viṣṇore kamuttamam rājādhirājāya prasaya sāhine namo vayam vai śravaṇāya kurmahe sabhe kāmān kāma kāmāya mahyam kāmeśvaro vaiśravaṇo dadāto kuberāya vaiśravaṇāya mahārājāya namaha om tat brahmā om tat dvāyo om tat ātmā satyam om tat sarvam om tat puran namaha andasyarati bhuteshu guhayam vishvamurtishu tvam yajñastvam vashatkalastvam indrastvam rudrastvam vishnustvam brahmatvam prajapatihi Kuntarapa apojyotirathorutam brahma bhurbhuvasuparom Athaitam vishnave charun nirvapati Yajna vai vishnu Yajna evan tatah pratitishthati Sotra jodhi Vishnave swaha yajna yaswaha pratishthayai svaheti narayanaya vidmahe vasudevaya dhimahi tanno vishnu prachodayat tatpurushaya vidmahe mahadevaya dhimahi tanno rudra prachodayat Ishana sarva vidyanam Ishvara sarva bhutanam Brahma adhipatir brahmano adhipatir brahma Shivo me astu sada shivom Lakshmim shira samudra rajatanayam Shri rangadhameshwarim Dasi bhuta samastadeva vanitam Lokaikadipankuram
मन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम् शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीश्वरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपाशमभीतिमुद्राङ्करैर्वहन्तीम् कमलासनस्ताम् बालार्ककोटिप्रतिभाम् त्रिनेत्राम् भजेऽहमम्बाम् जगदीश्वरीम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत्सोमस्य दोर्यस्य सर्वलिङ्गको स्थापयति पाणिमन्त्रम् पवित्रम् सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवः स्वमाम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो ममोन्मनाय नमः अघोरेभ्यो धघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वशिर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणाधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्त्यः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्मप्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्
vajranakhaya vidmahe dikshatagushtraya dhimahi tanno narasigumha prachodayat bhaskaraya vidmahe mahajyotikaraya dhimahi tanno aditya prachodayat vaishvanaraya vidmahe lalilaya dhimahi tanno agrih prachodayat kātyāyanāya vidmahe kanyakumāri dhīmahi tanno durjah prachodayat om svasti prajābhyah parivālayantām nyāyena mārgena mahīm mahīśāḥ गोब्राह्मणेभ्यः शुभमस्तु नित्यम् लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तो जीवन्तु शरदां शतम् ॐ शान्ति शान्ति शान्तिः सर्वे जनाः सुखिनो भवन्तु हरिः।